संस्कृत ईपीजी पाठशालायां भवतां भवतीनां च स्वागतं करोमि। मम नाम हरेराम त्रिपाठी अस्ति। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य सर्वदर्शन विभागस्य विभागाध्यक्षः अस्मि। इदानीं सम्प्रज्ञात समाधिः असम्प्रज्ञात समाधिश्चेति पाठांशं स्वीकृत्य वयं चर्चां कुर्मः। तत्र पाठ्यांशस्य तत्त्वानि सन्ति। चित्तवृत्तयः, चित्तवृत्तिसाधनं, समाधयः इति। पाठेऽस्मिन् ये विषयाः समुपस्थिताः भविष्यन्ति तेषु अन्यतमाः सन्ति अथ योगानुशासनं, योगस्य लक्षणं, चित्तभूमयः, चित्तवृत्तयः, योगे पुरुषस्य किं स्वभावः, प्रमाणं, विपर्ययः, विकल्पः, निद्रा, स्मृतिः, चित्तवृत्तिनिरोध साधनं, वैराग्यं, संप्रज्ञात समाधिः, तस्य भेदाश्च। असंप्रज्ञात समाधिः ईश्वरस्य स्वरूपं, ईश्वर प्रणिधानं, चित्तस्य विक्षेपाः, चित्तस्य प्रसादनं, ऋतंभरा प्रज्ञा चेति विषयाः समुपस्थिताः भविष्यन्ति। भारतीयास्तिकदर्शनेषु अन्यतमं दर्शनं योगदर्शनं विद्यते। योगदर्शनस्य अपरं नाम अध्यात्मविद्या इति उपनिषत्सु प्रसिद्धेयं विद्या वर्तते। सर्वप्रथमं हिरण्यगर्भः योगदर्शनम् अकथयत् वा ऋषीन् प्रति उपदिदेश। हिरण्यगर्भस्य योगमाश्रित्य महर्षि पतञ्जलिः योगसूत्रं प्रणिनाय। तत्र 4 पादाः सन्ति। तेषु अन्यतमः प्रथमश्च पादो वर्तते। तम् आश्रित्यैव चित्तवृत्तीनां तथा साधनानां, चित्तस्थ विक्षेपाणां, चित्तप्रसादनस्य साधनानां च विवरणम् अहं करोमि। तत्र संप्रज्ञात समाधिः, असंप्रज्ञात समाधिश्चेत्यादीनां विषयाणां निरूपणं पाठेऽस्मिन् भविष्यति। अथ योगानुशासनम्। उपर्युक्तसूत्रेण योगशास्त्रस्य अनुशासनं क्रियते। अथ शब्दस्य 5 अर्थाः भवन्ति। अनन्तरम् अधिकारः, मङ्गलं, प्रश्नः, पूर्णता च। एतेषु अन्यतमः अधिकारः वर्तते। तथा चाधिकारार्थः अथ शब्दस्य अर्थः भवति। अधिकारशब्दः योगरूढतया आरम्भण एव मुख्यः इति शास्त्रस्य अधिकार्यत्वं मुख्यमेवास्ति। यत्र च अथ शब्दस्य अधिकार्यत्वम् उच्यते यथा अर्थशः ज्योतिषः इत्यत्र अधिकार्यशास्त्र विषयतया अत्रापि तदेव अर्थः। अथ शब्दस्य च उच्चारणमात्रेण मङ्गलत्वम् अपि भवति। अतएव स्मृतौ उक्तम् ओङ्कारश्चाथ शब्दश्च द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मान् माङ्गलिका उभौ। हिरण्यगर्भः योगस्य वक्ता नान्यः पुरातनः याज्ञवल्क्यवचनात्। तर्हि कथं महर्षेः पतञ्जलेः योगशास्त्रस्य कर्तृत्वं जनाः विद्वांसश्च वदन्ति इत्याशङ्कायाम् उच्यते सूत्रकारेण योगानुशासनमिति। शिष्टस्य अनुशासनं न तु शासनमिति। अनुशिष्यते अनेन इत्यनुशासनम् इति व्युत्पत्त्या अनुशासनशब्दार्थः शास्त्रं युजसमाधौ इत्यनेन योगशब्दस्य निष्पत्तिः भवति। तस्यार्थः समाधिः। युज्यते अनेन इति योगः इति व्युत्पत्त्या युजधातुतः करणाधिकरणयोश्च इति सूत्रेण करणे घञ् प्रत्ययः भवति। स च योगः संप्रज्ञात समाधेः वाचकः भवति। योजनं योगः इति व्युत्पत्त्या भावे इति सूत्रेण भावे
घञ् प्रत्ययो भवति। स च योगः असंप्रज्ञातसमाधेः वाचकः भवति। योगशब्दस्तु योगस्य लक्षणं तस्य भेदः साधनं फलञ्च इत्यादीनां वाचकः भवति। कस्मिंश्चित् शास्त्रे प्रवृत्तये अनुबन्धचतुष्टयं भवति। अधिकारी, विषयः, प्रयोजनं, सम्बन्धश्च। अनुपश्चात् वध्नन्ति इति अनुबन्धाः। योगानुशासनशब्दस्य प्रयोगं कृत्वा सूत्रकारः कैवल्याभिलाषिम् अणिमाद्यैश्वर्यस्य अभिलाषिणम् एव अस्य शास्त्रस्य अधिकारी वर्तते इति उक्तवान्। सलक्षण सभेद ससाधन सफल योगस्य प्रतिपादनत्वात् योगः विषयः कैवल्य प्राप्तिः प्रयोजनं शास्त्रस्य योगस्य च प्रतिपाद्य प्रतिपादक भावः एव संबंधः विद्यते इति प्रथमसूत्रेण महर्षि पतंजलिः निरूपितवान्। योगस्य लक्षणं पतंजलिना भणितं। योगश्चित्तवृत्तिनिरोधः। अत्र लक्ष्यः योगः। चित्तवृत्तेः निरोधत्वं लक्षणं भवति। चित्रस्य प्रमाण विपर्यय विकल्प निद्रा स्मृतयः पंचवृत्तयः भवन्ति। तेषां निरोध एव योगः इति। चित्तं प्रख्या प्रवृत्तिशीलत्वात् त्रिगुणं भवति। योगकाले राजस तामस सात्विक वृत्तीनां निरोधः योगः इत्युच्यते। तदा संप्रज्ञात समाधौ अव्याप्तिः भविष्यति। यतो हि संप्रज्ञात योगे राजसिक तामसिक वृत्तीनां निरोधः भवति। ध्येयाकार सात्विक वृत्तिस्तु भवति एव। अतएव भाष्यकारेण व्यासेन उच्यते सर्वशब्दाग्रहणात् संप्रज्ञातोऽपि योगः इत्याख्यायते। क्षिप्तादि पंचभूमयः भवन्ति। तत्र एकाग्रे चेतसि यथार्थ पदार्थं प्रद्योतयति। अविद्यादि पंचक्लेशान् क्षिणोति। कर्म बंधनानि श्लथयति। निरोधमभिमुखं करोति। स संप्रज्ञात योगः भवति। चित्तस्य राजसिक तामसिक सात्विक वृत्तीनां निरोधस्तु असंप्रज्ञात योगे एव भवति इत्युच्यते। चित्तभूमयः चित्तस्य अवस्था विशेष एव चित्तभूमि शब्देन कथ्यते। सा च पंचविधा भवति। क्षिप्तं मूढ़ं विक्षिप्तं एकाग्रं निरोढमिति। प्रख्यारूपं हि चित्तं प्रकृतेः सात्विक परिणामः विद्यते। अतएव ज्ञानस्वरूपम् अस्ति। तथापि यदा सत्वगुणस्य न्यूनता भवति रजस्तमोभ्यां संसृष्टं चित्तमैश्वर्यप्रियं भवति तच्च क्षिप्तं चित्तम् इति। यस्मिन् काले चित्तं सत्वगुण रजोगुणयोः न्यूनत्वम् आश्रित्य तमोगुणस्य यदा आधिक्यं जायते तदा चित्तमधर्माज्ञान अवैराग्य अनैश्वर्य निद्रादिषु युक्तं चित्तं मूढपदवाच्यः भवति। चित्तस्य अवस्था इयं वर्तते इति। तदेव चित्तं यस्मिन् काले धर्म ज्ञान वैराग्य ऐश्वर्य विषयाणाम् अभिमुखं भवति क्षिप्त विशिष्टत्वात् विक्षिप्त पदवाच्यः भवति। चित्तमिदं यदा रजोगुण रूपमलस्य लेशमात्र रहितं भवति ज्ञानस्वरूपे अवस्थितो भवति तदा सत्व पुरुषान्यताख्यातिमात्रं धर्ममेघ नामक संप्रज्ञात समाधिनिष्ठं भवति। चित्तस्य इयम् अवस्था एकाग्रपदवाच्यो भवति। यतो हि योगिनः धर्ममेघ समाधिनिष्ठं चित्तं प्रसंख्यानम् इत्यनेन वदन्ति।
ध्येयाकार सात्विक बुद्धि वृत्तिरूप विवेक ख्याति अस्ति। विवेक ख्याति चित्त शक्ते विपरीत स्वभाव विद्यते। तस्यां रागरहितं चित्तं विवेक ख्यातं निरूढद्धि। चित्तस्य अवस्था इयं निरूढ़ शब्देन उच्यते। चित्तवृत्तयः चित्तस्य वृत्तयः पंच भवन्ति। प्रमाण विपर्य विकल्प निद्रा स्मृतयः इति। बाह्य विषयाकारेण परिणतं चित्तं चित्तवृत्तिः यद्वा यस्य कस्यापि विषयस्य आकाराकारिता चित्तस्य अवस्था चित्तवृत्तिः। यद्यपि बाह्य विषयाः असंख्याः सन्ति तेषाम् आकाराः अपि अनन्ताः सन्ति तथापि तेषां सर्वेषां पंचवृत्तिषु मध्ये अंतर्भावो भवति। योगे पुरुषस्य किं स्वभावः? सर्ववृत्तिनिरोधे असंप्रज्ञात समाधौ चित्तशक्ति रूप पुरुषस्य आरोपित शांत घोर मूढ़ रहित निर्विषय चैतन्य मात्र प्रकाश स्वरूपे अवस्थिति भवति। अतएव सूत्रकारेण उच्यते तदा द्रष्टुः स्वरूपे अवस्थानं। स्वरूप प्रतिष्ठा तदानीं चित्त शक्तिर यथा कैवल्ये वर्तते। अतएव सूत्रकारेण उच्यते तदा द्रष्टु स्वरूपे अवस्थानं। स्वरूप प्रतिष्ठा तदानीं चित्त शक्तिर यथा कैवल्ये। व्युत्थान चित्ते यद्यपि पुरुषः नित्यः कूटस्थः विद्यते तथापि बुद्धि द्वारा समर्पित विषयत्वात् वृत्तेः स्वरूपस्य सदृश स्वरूप रूपेण चित्त शक्ति रूपः पुरुषः भासते। यथा चित्तमयस्कांत मणिकल्पम सन्निधि मात्रोपकारी दृश्यत्वेन स्वयं भवति पुरुषस्य स्वामिनः इति भाष्यकारः वदति। चित्तवृत्तिबोधे पुरुषस्य अनादिकालतः संबंधः हेतुः भवति। प्रमाणमपि चित्तवृत्तिरेव विद्यते। प्रमीयते अनेन इति प्रमाणम् इति व्युत्पत्त्या प्रमाकरणत्वं प्रमाणस्य लक्षणं। तच्च प्रमाणं योगनये त्रिविधं वर्तते। अतएव पतंजलिना उक्तं प्रत्यक्षानुमानागमाः प्रमाणानि। प्रत्यक्षानुमान शब्दाः त्रीणि प्रमाणानि भवन्ति योगदर्शने। तत्र प्रथमं प्रमाणं प्रत्यक्षं भवति। इन्द्रियेण चित्तस्य बाह्य विषयाणां संबंधे सति तद्विषया सामान्य विशेष रूप विषय पदार्थयोः विशेषांशस्य प्रधान रूपेण निश्चयात्मिका वृत्तिः प्रत्यक्ष प्रमाणम् इति। इंद्रियैः घटाद्याकारा या चित्तवृत्तिः सैव प्रत्यक्ष प्रमाणम् इति। अतएव भाष्यकारैः उच्यते इंद्रिय प्रणालिकया चित्तस्य बाह्य वस्तुपरागात् तद्विषया सामान्य विशेषात्मनः अर्थस्य विशेषावधारण प्रधानः वृत्तिः प्रत्यक्षं प्रमाणम्। बुद्धिस्वरूपः पुरुषनिष्ठः चित्तवृत्तिबोधः चित्तवृत्तिविषयकं ज्ञानं प्रमाणस्य फलं भवति। चित्तस्य वृत्तिरूप व्यापारः चित्ते भवति। चित्ते वृत्तिरूप व्यापारस्य पौरुषेयबोधरूप फलं पुरुषे भवति। अनुमानस्य विषयस्य अज्ञादिसाध्यस्य अज्ञादिसाध्यवत्वेन पर्वतादिपक्षसदृश महान सादौ वृत्तिः एवं अज्ञादिसाध्याभाववत्वेन पर्वतादिपक्षात् भिन्न जलहृदादौ व्यावृत्तः यः सम्बन्धः अज्ञादिसाध्यस्य धूमादिहेतौ अभिनाभाव संबंधः तद्विषयिका सामान्यावधारण प्रधानावृत्तिः अनुमान प्रमाणम्। यथा चंद्र तारकं गतिमत् देशांतर प्राप्तेः चैत्रवत् जन्नैवं तन्नैवं यथा विन्ध्यः। अतएव व्यासेन निरूपितं
अनुमेयस्य तुल्यजातीयेषु अनुवृत्तः भिन्नजातीयेभ्यः व्यावृत्तः संबंधः तत्तद्विषया सामान्यावधारण प्रधाना वृत्ति अनुमानम यथा देशांतर प्राप्तेः गतिमच्चंद्रतारकं चैत्रवत् विन्ध्यश्च अप्राप्तेः अगतिः यथाभूतस्य अर्थस्य उपदेष्टा पुरुषः आप्तः तस्य वाक्यं शब्द प्रमाणं भवति। अतएव न्यायसूत्रकारेण उक्तम् आप्तोपदेशः शब्दः योगदर्शने तु आप्तपुरुषेण प्रत्यक्षेण वानुमानेन स्वज्ञात विषयं परत्र तद्विषयक ज्ञानोत्पादये शब्देन उपदिश्यते। शब्दात् तदर्थ विषयाः श्रोतुः वृत्तिः आगम प्रमाणमिति। अत्र योगसूत्रस्य भाष्यकारेण महर्षि व्यासेन उच्यते आप्तेन दृष्टः अनुमितः वार्थः परत्र स्वबोध संक्रांतये शब्देन उपदिश्यते। शब्दात् तदर्थ विषया वृत्तिः श्रोतुः आगमः विपर्ययः चित्तस्य वृत्तिः विपर्ययः अपि भवति। सूत्रकारेण उक्तं विपर्ययः मिथ्याज्ञानम् अतद्रूप प्रतिष्ठम् अत्र विपर्ययः लक्ष्यः मिथ्याज्ञानं लक्षणम् अतद्रूप प्रतिष्ठं मिथ्याज्ञानस्य विशेषणं वर्तते। यः पदार्थः यथार्थरूपेण स्थितः न भवति शुक्तौ रजत ज्ञानवत् तद मिथ्याज्ञानं विपर्यय शब्देनोच्यते। यथा शुक्तौ इदं रजतम् इति ज्ञानं जायते ज्ञानमिदम् उत्तरकालिकं नेदं रजतम् इति ज्ञानेन बाध्यते। अतएव उच्यते यतः प्रमाणेन बाध्यते भूतार्थ विषयत्वात् प्रमाणस्य तत्र प्रमाणेन बाधनम् अप्रमाणस्य दृष्टम् तद् यथा विचंद्रदर्शनम् एतद् विषयेण एकचंद्रदर्शनेन बाध्यते इति विकल्पः। या चित्तवृत्तिः वस्तु शून्यालीक पदार्थ विषयिका भवति अथ च अलीक पदार्थाकारेण अनुपाती भवेत् सा चित्तवृत्तिः विकल्प पदवाच्यः भवति। यथा बंध्या पुत्र आगच्छति इति वाक्यात् शब्दजन्य ज्ञानेन बंध्या पुत्र इति अलीक बंध्या पुत्राकार चित्तस्य परिणाम रूप वृत्ति विशेषः विकल्पः इति। अतएव सूत्रकारेण उच्यते शब्द ज्ञानानुपाती वस्तु शून्यो विकल्पः। विकल्पस्य प्रमाणे अपि अंतर्भावः न भवति न विपर्यये अपितु वस्तु शून्यत्वेपि शब्द ज्ञान माहात्म्य निबंधनः व्यवहारः दृश्यते। यथा चैतन्यं पुरुषस्य स्वरूपं तथैव प्रतिषिद्ध वस्तुधर्मा निष्क्रियः पुरुषः तिष्ठति वाणः स्थास्यति स्थित इति। निद्रा निद्रा चित्तवृत्तिः अस्ति। अत्र कतिपय दार्शनिकाः विरोधं कुर्वन्ति। अभाव प्रत्यया लंबना वृत्तिः जाग्रत स्वप्न पदार्थ विषयिकायाः चित्तवृत्तेः कारणं यत् सत्वगुणस्य रजोगुणस्य आवरणस्वरूपं तमोद्रव्यरूपम् अज्ञानं तादृशा ज्ञान विषयिकाया चित्तवृत्तिः सा निद्रापदवाच्या भवति। अतएव सूत्रकारैः उक्तम् अभाव प्रत्यया लंबना वृत्तिर्निद्रा तात्पर्यम् इदं वर्तते यत् बुद्धिसत्त्वं त्रिगुणात्मकं विद्यते अन्योन्यं प्रति सत्वादिगुणाः परस्परम् अभिभवं कुर्वन्ति। यदा सत्वगुणं रजोगुणञ्च अभिभूय इन्द्रियादिसमस्त ज्ञानकरणानि आवरणशीलः तमोगुणः अभिभूतो भवति तस्मिन् समये चित्तवृत्तेः विषयाकारस्य कारणीभूतानाम् इंद्रियाणाम् अभावात् बुद्धिसत्त्वस्य विषयाकाररूपेण परिणमनाभावात् तमोगुण विषयाकारात् तमोगुणप्रधाना चित्तवृत्तिः उदेति सैव चित्तवृत्तिः निद्रापदवाच्या भवति। सा च वृत्तिः संप्रबोधे प्रत्यवमर्शात्
प्रत्यय विशेषः कथम सुखम अहम अस्वाप्सम न किंचित अवेदिशम प्रसन्नम मे मनः प्रज्ञां मे विशारदी करोति स्मृति अनुभूत विषयाणां पुनः चेतसी आरोह पूर्वकः यह अनुभव मात्र विषयकः चित्तवृत्ति विशेषः स च स्मृतिपदवाच्यः भवति। स्मृतेः लक्षणं प्रतिपादयन् आह सूत्रकारः अनुभूत विषया संप्रमोषः स्मृतिः। अत्र अनुभूतपदेन पौरुषेयबोधरूप ज्ञानेन ज्ञात विषयः ग्राह्यः, विषयपदेन घटादि विषयः ग्राह्यः। असंप्रमोष पदेन ये अर्थाः अनुभवेन गृहीताः तन्मात्र विषयकं ज्ञानम् एव ग्राह्यं भवति। तत्र ग्रहणाकारपूर्वा बुद्धिः ग्राह्याकारपूर्वा स्मृतिः यथार्था ये यथार्थभेदेन स्मृतिः द्विविधा भवति। सर्वाः स्मृतयः प्रमाण विपर्यय विकल्प निद्रा स्मृतीनाम् अनुभवात् प्रभवन्ति। चित्तवृत्ति निरोध साधनम् अभ्यास वैराग्याभ्यां चित्तवृत्तीनां निरोधः भवति। तत्व विवेकाय योगाभ्यासेन विषय विषयक वैराग्येण च चित्तवृत्तीनां निरोधः जायते। चित्तस्वरूपा नदी आंतरिक रूपेण बाह्य रूपेण वा वहति। मोक्षाभिमुखं भूत्वा विवेक विषय निम्ना चित्त नदी वहति सा च कल्याण वहा। बाह्य विषयान् स्वीकृत्य संसाराभिमुखं भूत्वा अविवेक विषय निम्ना भोगपर्यन्तं चित्त नदी वहति सा च दुःखजनिका। तत्र पाप वहा प्रवाहस्य विषयस्रोतः वैराग्येण खीलीक्रियते। विवेक दर्शनाभ्यासेन विवेक स्रोतः उद्घाट्यते। अतः विवेक दर्शनाभ्यासेन वैराग्येण च चित्तवृत्तीनां निरोधः भवति। अतएव श्रीमद्भगवद्गीतायाम् उक्तञ्च असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। चित्तवृत्तिः निरोधे चित्तस्य स्थिरता निमित्तं यत् मानसिकोत्साहपूर्वकं यम नियमादि योगांगानाम् अनुष्ठानम् अभ्यासः भवति पतंजलिना उक्तं। तत्र स्थितौ यत्नः अभ्यासः चित्तस्य आवृत्तिकस्य प्रशान्तवाहिता स्थितिः तदर्थं प्रयत्नः विरिजम् उत्साहः तत्पिपादयिषया तत्साधनानुष्ठानम् अभ्यासः। वैराग्येण बाह्यवृत्तीनां निरोधः जायते। लौकिक स्रक् चन्दनवनिता अन्नपानादि विषयेषु तृष्णारहितं स्वर्गादि पारलौकिकामृत पानादि जन्य विलक्षणानंदरूप विषयेषु तृष्णारहितं मुमुक्षोः चित्ते वशीकार संज्ञा वैराग्यम भवति। अतएव सूत्रकारोपि वदति दृष्टानुश्रविक विषय वितृष्णस्य वशीकार संज्ञा वैराग्यम। व्यासेनापि उक्तं स्त्रियोन्नं पानमैश्वर्यम् इति दृष्ट विषये विरक्तस्य स्वर्गवैदेह्य प्रकृतिलयत्व प्राप्तावानुश्रविक विषये वितृष्णस्य दिव्यादिव्य विषय संप्रयोगे अपि चित्तस्य विषयदोषदर्शिनः परसंख्यानबलात् अनाभोगात्मिका हेयोपादेय शून्या वशीकार संज्ञा वैराग्यम। अपरापर वैराग्य भेदेन तद्विधं भवति। अपर वैराग्यम संप्रज्ञात समाधौ हेतुः भवति। पर वैराग्यं तु असंप्रज्ञात समाधौ हेतुः भवति। संप्रज्ञात समाधि तस्य भेदाश्च सम्यक् संशय विपर्यय रहितत्वेन प्रकर्षेण ज्ञायते ध्येयस्य स्वरूपं येन स संप्रज्ञात समाधिः।
इति। संप्रज्ञात समाधि एव सविकल्पक समाधि शब्देन उच्यते। संप्रज्ञात समाधेः वितर्कानुगत विचारानुगतानंदानुगता स्मितानुगत भेदात् सवितर्क सविचार सानंद सास्मित समाधि रूपेण चत्वारः भेदाः भवन्ति। अतएव सूत्रकारः आह वितर्क विचारानंदा स्मितानुरूपा नुगमात् संप्रज्ञातः। भाष्यकारेण उक्तम् वितर्कश्चित्तस्य आलम्बने स्थूल आभोगः सूक्ष्मः विचारः आनंदो ह्लादः एकात्मिका समविदस्मिता। तत्र प्रथमश्चतुष्टयानुगतः समाधिः सवितर्कः, द्वितीयो वितर्क विकलः सविचारः, तृतीयो विचार विकलः सानंदः, चतुर्थस्तद्विकलः अस्मिता मात्र इति। विषयांतर परिहार पूर्वकं कस्मिंश्चित् ध्येय पदार्थे पुनः पुनश्चित्तस्य निवेशनं भावना इति। भावनायाः विषयः भाव्यमिति। योगदर्शने प्रकृतिः बुद्धिः अहंकारः पंचतन्मात्राणि एकादशेन्द्रियाणि पंचमहाभूतानि पुरुषः ईश्वरश्चेति षड्विंशतिः तत्त्वानि भवन्ति। एतानि तत्त्वानि ग्राह्यं ग्रहणं ग्रहीता चेति भेदात् त्रिविधानि भवन्ति। ग्राह्यम् अपि स्थूल सूक्ष्म भेदेन द्विविधं भवति। पंचमहाभूतानि स्थूल विषयत्वात् स्थूल ग्राह्यं, पंचतन्मात्राणि सूक्ष्म विषयत्वात् सूक्ष्म ग्राह्यम् इति। एकादशेन्द्रियेभ्यः विषयाणां ग्रहणं भवति, अतः ग्रहणमिति। अहंकार बुद्धि प्रकृति पुरुषाः विषयाणां ग्राहकत्वात् ग्रहीतृपदवाच्याः भवन्ति। यथा धनुर्विद्यायाः अध्येता क्षत्रिय कुमारः सर्वप्रथमं स्थूल लक्ष्यं साधयितुम् अभ्यासं कृत्वा तदनन्तरं सूक्ष्म लक्ष्यं साधयितुम् अभ्यासे प्रवृत्तः भवति। तथैव मुमुक्षुः योगी स्थूल विषयाणां भावनाभ्यासं सम्पाद्य सूक्ष्म विषयस्य भावनायां प्रवृत्तः भवति। एवञ्च उक्त स्थूलग्राह्य पदार्थ वितर्क रूप ज्ञान विशेषस्य विषयत्वात् वितर्कः कथ्यते। एतद् विषयक भावना वितर्कानुगत ग्राह्य समापत्ति रूपः संप्रज्ञात समाधिः अस्ति। सूक्ष्म ग्राह्य पदार्थ विचार रूप ज्ञान विशेषस्य विषयत्वात् विचारः कथ्यते। एतद् विषयक भावना विचारानुगत ग्राह्य समापत्ति रूप संप्रज्ञात समाधि भवति। उक्त ग्रहण पदार्थ विषयक भावना सत्व स्वरूपानंद विषयकत्वात् आनंदः कथ्यते। एतद् विषयक भावना आनंदानुगत ग्रहण समापत्ति रूप संप्रज्ञात समाधिर्भवति। एवञ्च उक्त ग्रहीतृ पदार्थ अहम अस्मि इत्याकारक अस्मितारूप ज्ञान विशेषस्य विषयत्वात् अस्मिता कथ्यते। एतद् विषयक भावना अस्मितानुगत ग्रहीतृ समापत्ति रूप संप्रज्ञात समाधि भवति। असंप्रज्ञात समाधि वितर्क विचार सानंद सास्मित भावना रूप वृत्तेः अभावस्य यत् कारणं परवैराग्यं तस्याभ्यासपूर्वकं निर्वृत्तिकचित्तस्य अवस्थानम् असंप्रज्ञात समाधिः इति। यथा भर्जितं बीजभाङ्कुर करणे असमर्थः भवति तथैव निरोद्धचित्तमपि वृत्तिस्वरूपस्य अंकुरजनने असमर्थः भवति। केवलस्वरूपमात्र शेषः भवति। चित्तस्य संस्कारशेषावस्था प्राप्तिः परवैराग्यस्य अभ्यासेनैव सम्भवति। अतएव पतञ्जलिना उक्तं विराम प्रत्याभ्यासपूर्वः संस्कारशेषोऽन्यः
भाष्यकारोऽपि वदति सर्ववृत्ति प्रत्यस्तमये संस्कारशेषो निरोधश्चित्तस्य समाधिरसं प्रज्ञातः तस्य परं वैराग्यम उपायः। असंप्रज्ञात समाधिरेव निर्वीजः समाधिः तस्यापि निरोधे सर्वनिरोधान् निर्वीजः समाधिः। परवैराग्याभ्यासात् प्रज्ञायाः प्रज्ञासंस्कारस्य निरोधे सति नूतनपुरातन सर्वसंस्काराणां निरोधात् निर्वीजः समाधिः स च असंप्रज्ञातसमाधिः इति। असंप्रज्ञातसमाधौ ज्ञाता ज्ञेयं ज्ञानञ्चेति तत्त्वानां लयः जायते। ईश्वरस्य स्वरूपं योगदर्शने षड्विंशतितमं तत्त्वम् ईश्वरः विद्यते। अविद्यास्मितारागद्वेषाभिनिवेशाः पञ्चक्लेशाः भवन्ति। रागद्वेषक्लेशैः उत्पन्नानि शुभाशुभकर्माणि पुण्यपापपदवाच्यानि भवन्ति। पुण्यपापयोः फलं जातिः आयुः सुखदुःखात्मक भोगश्च विपाकपदवाच्यो भवति। सुखदुःखात्मक भोगजन्या चित्ते स्थिता वासना आशयपदवाच्या भवति। तथा च अविद्यादि पंचक्लेशाः शुभाशुभकर्माणि विपाकः आशयश्चेति रहितः ईश्वरो विद्यते। अतएव पतंजलिना उक्तं क्लेश कर्म विपाकाशयै रपरामृष्टः पुरुष विशेषः ईश्वरः। ईश्वरस्य सदा क्लेशादिशून्यत्वे प्रमाणमुच्यते। तत्र यः परमात्मा हि सनित्यं निर्गुणः स्मृतः। कर्मात्मा पुरुषोऽसौ मोक्षबन्धैः स युज्यते इति गीतायामुक्तम्। नारदीपुराणे तु परस्तु निर्गुणः प्रोक्तो ह्यहङ्कारयुतोऽपरः अन्यच्चाप्योक्तं नैवाहस्तस्य न निशा नित्यस्य परमात्मनः प्रकृतेः वैषम्यहेतुः क्षोभोऽपि ईश्वरेच्छातः एव। अतएवोक्तं प्रकृतिं पुरुषं चैव प्रविश्यात्मेच्छया हरिः क्षोभयामास सम्प्राप्ते सर्गकाले व्ययौ। याज्ञवल्क्योऽपि वदति क्लेशकर्म विपाकाद्यैर्वासनाभिस्तथैव च अपरामृष्टमेवाह पुरुषं हीश्वरं श्रुतिः। शास्त्र प्रामाण्य विद्यमानत्वात् शास्त्रात् यथोक्तस्य ईश्वरस्य सिद्धिर्भवति। ईश्वरस्य च उपाधौ प्रमाणमस्ति श्रुतिः। अतएवोक्तं कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इति। ईश्वर प्रणिधानम् ईश्वरस्य भक्तिविशेषात् प्राप्तस्य ईश्वरानुग्रह कारणात् योगिनः कैवल्यम् अवाप्नुवन्ति। अतएवोक्तं सूत्रकारेण ईश्वर प्रणिधानाद्वा स च ईश्वरः सर्वज्ञो भवति। ब्रह्मादीनां गुहः ईश्वरो वर्तते यतो हि तस्यावच्छेदकः कालः न भवति। ईश्वरस्य वाचकः प्रणवः भवति तस्य वाचकः प्रणवः इति सूत्रं प्रमाणमस्ति। प्रणवस्य जपेन ईश्वरभावनया चित्तवृत्तीनां निरोधः जायते। चित्तस्य विक्षेपाः चित्तस्य विक्षेपकारकाः अन्तरायाः भवन्ति। ईश्वरप्रणिधानेन अन्तरायानाम् अभावो भवति। चित्तस्य विक्षेपकाः अन्तरायाः न भवन्ति। व्याधिः स्त्यानं संशयः प्रमादः आलस्यम् अविरतिः भ्रान्तिदर्शनम् अलब्धभूमिकत्वम् अनवस्थितत्वं चेति विक्षिपन्ति योगात् अपनयन्ति इति विक्षेपः। धातुरस करवैषम्यं व्याधिः चित्तस्य अकर्मण्यत्वं स्त्यानम् उभयकोटेः भानं संशयः। समाधि साधनानाम् अभावनं प्रमादः। कायस्य चित्तस्य च गुरुत्वात् अप्रवृत्तिः आलस्यं। चित्तस्य विषयेण सह संयोगाभिकांक्षारूप वैराग्यस्य अभावः। भ्रान्तिदर्शनं विपर्ययज्ञानम् अलब्धभूमिकत्वं समाधिभूमेः अलाभः। लब्धाया भूमौ चित्तस्य प्रतिष्ठा
अनवस्थितत्वं चेति नवविक्षेपाः भवन्ति। दुःखदौर्मनस्याङ्गमेजयत्व श्वास प्रश्वास विक्षेपसः भुवः इति चित्तस्य प्रसादनम्। मैत्री करुणा मुदिता उपेक्षा चेत्यादीनां सुख दुःख पुण्यापुण्य विषयाणां भावनायाः चित्तस्य प्रसादनं भवति। सर्वप्राणिषु सुख संभोगापन्नेषु मैत्रीं भावयेत्, दुःखितेषु करुणां भवेत्, पुण्यात्मकेषु मुदितां भावयेत्, अपुण्यशीलेषु उपेक्षां भावयेत्। एतेभ्यः धर्मविशेषोत्पद्यते ततश्च चित्तं प्रसीदति। अतएव उक्तं मैत्री करुणा मुदितोपेक्षाणां सुख दुःख पुण्यापुण्य विषयाणां भावना तश्चित्त प्रसादनम्। ऋतंभरा प्रज्ञा निर्विचार समाधेः वैशारद्ये सति अध्यात्म प्रसादे योगी प्राप्नोति। निर्विचार समाधेः वैशारद्ये सति अध्यात्म प्रसादम योगी प्राप्नोति। अतएव उक्तं प्रज्ञा प्रसादमारुह्य अशोच्य शोचतो जनान् भूमिष्ठानिव शैलस्थः सर्वान् प्राज्ञोनुपश्यति। निर्विचार समाधेः वैशारद्यात् यन्यः अध्यात्म प्रसादः तस्मात् एकाग्रचित्तस्य योगिनः ऋतंभरा प्रज्ञा जायते। अतएव उक्तं ऋतंभरा तत्र प्रज्ञा। तथा च उक्तं आगमेनानुमानेन ध्यानाभ्यासरसेन च त्रिधा प्रकल्पयन् प्रज्ञा लभते योगमुत्तमम्। बुद्धिवृत्तिः यदा सत्यं धारयति तदा ऋतंभरा प्रज्ञा भवति। विषय संग्रह समाधिपादस्य मुख्याः विषयाः पाठेऽस्मिन् प्रतिपादिताः सन्ति। योगस्य अनुशासनम् इत्यारभ्य ऋतंभरा प्रज्ञापर्यन्तम् 19 विषयाणां निरूपणम् अत्र विद्यते। भारतीयदर्शनेषु चित्तवृत्तेः अधिकं महत्त्वम् अस्ति। तत्रापि प्रमाणाख्यायाः चित्तवृत्तेः प्राधान्यं वर्तते। प्रमाण विपर्य विकल्प निद्रा स्मृतीनां निरूपणं विधाय तदनन्तरं चित्तवृत्ति निरोध साधनस्य निरूपणं विद्यते। समाधेः साधनं वैराग्यस्य तदनन्तरं संप्रज्ञात समाधेः अवान्तरभेदानां प्रतिपादनं विद्यते। समाधौ उपयोगिनः ईश्वर प्रणिधानस्य ईश्वरस्य च स्वरूपं यथा शास्त्रं निरूपितम् इति तदनन्तरं चित्तस्य विक्षेपाणां चित्तप्रसादनस्य ऋतंभरा प्रज्ञायाश्च निरूपणम् अत्रोपलभ्यते। मध्ये निर्वीज समाधिस्वरूपस्य असंप्रज्ञात समाधेः अपि निरूपणं यथाशास्त्रं मया प्रतिपादितम् इति। शुभमस्तु। धन्यवादः।